सर्वेभ्यः नमस्काराः। मम ध्वनिः सम्यक् श्रूयते वा? आमण्ण श्रूयते। कक्ष्यां प्रारभामहे। येनाक्षरसमां नाजमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। येन धौता गिरः सां विमलैः शब्दवारिभिः तमश्चाज्ञानजं भिन्नं तस्मै पाणिनये नमः। अज्ञानान्धस्य लोकस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। First we'll revise the second pada, then we will go for the teaching. ये केऽपि वक्तुमिच्छन्ति कृपया हस्तम् उन्नयन्तु. Those who would like to tell, kindly raise your hand. अपराजिता. हाँ महोदय। पूर्वत्रासिद्धं अथ पाणिनीयसूत्रपाठे अष्टमाध्याये द्वितीयः पादः। पूर्वत्रासिद्धं न लोपः सुप्स्वरसंज्ञातु विधिषु कृति न मुने उदात्तस्वरितयोर्यणस्वरितोऽनुदात्तस्य एकादेश उदात्तेनोदात्तः स्वरितो वानुदात्ते पदादौ न लोपः प्रातिपदिकान्तस्य न हि सम्बुद्ध्योः मादुपधायाश्च मतोर्बोयवादिभ्यः झयः संज्ञायाम् आसन्दीवदष्ठीवच्चक्रीवत्कक्षीवद्द्रुमण्वच्चर्मण्वती उदन्वानुदधौ च राजन्वांसौ राज्ये छन्दसीरः अनोनुट् नाद्घस्य गृपोरोलः उपसर्गस्यायतौ ग्रोयङि। धन्यवादाः. सम्यक् धन्यवादाः. नेक्स्ट चित्रा श्रीकांत भगिनी. नमस्कारः महोदय। अचि विभाषा परेश्च गाङ्कयोः संयोगान्तस्य लोपः रात्सस्य धीच झलो झलि ह्रस्वादङ्गात् इट ईटि स्को संयोगाद्योरन्ते च चोः चोः होडः दादेर्धातोर्गः वादृहमुहश्नुहश्निहां नहोधः आहस्तः व्रश्च भ्रश्च सृज मृज यज राज द्राजश्चशांशः एकाचो बशो भजशन्तस्य द्वोः ददस्ततोश्च जलाञ्जशोन्ते जशस्तथोर्धोर्धः षडोः कस्सि जशस्ततोर्धोधः धोधः. तत्र धोधः इत्यत्र पुनः रेफः नास्ति. जशस्तथोर्धोधः. धोधः. जशस्तथोर्धोधः षडोः कस्सि अलम्. धन्यवादः. सम्यक्. आने भगिनी. Namaste. Can you hear me? Yes. षड्होः कसि रथाभ्यानिष्ठातो न पूर्वस्य च दः संयोगादेरातो धातोर्यण्वतः ल्वादिभ्यः ओदितश्च क्षियो दीर्घात् श्योस्पर्शे आञ्चो नपादाने दिवो अञ्चो नपादाने दिवो विदिगीषायां निर्वाणो वाते शुशः कः
पचोचः क्षायो मह पचो वह वह oh sorry वह yeah प्रचो वह क्षायो पचो excuse me पचो pacho I said second time when you told it, it was heard like pracho. oh really पचो वह क्षायो मह प्रस्त्योन्यत्तरस्याम् अनुपसर्गात् फुल्लक्षीबकुशोल्लाघाः कृशोल्लाघाः नुदविदोन्दत्राघ्राह्रीभ्योऽन्यत्तरस्याम् नद्याख्याप्रमूर्च्छिमदाम् वित्तो भोगप्रत्यययोः भित्तं शकलं ऋणमाधमर्ण्ये धन्यवादः धन्यवादः नेक्स्ट जानकी राजाराम भगिनी नमस्ते महोदय नमस्कारः न सत्त निषत्तानुत्त प्रतूर्त सूर्त गूर्तानिच्छन्दसि क्विन् प्रत्ययस्य कुः न शेर्वा मोनो धातोः वोश्च ससजुषोरुः अवयाश्वेतवाः पुरोडाश्च अहन् रोसुपि अम्नरूधरवरित्युभयता छन्दसि भुवश्च महाव्याकृतेः वसुस्रंसु ध्वंस्वनहुडान्दः तिप्यनस्तेः क्षमतां वसु वसुस्रंसु ध्वंस्वनडुहां डुहां हुडाम् इति उक्तवती अस्तु महोदय क्षम्यता वसुस्रंसु ध्वंस्वन हुडाम् सारी डुहां दः वसुस्रंसु ध्वंस्वन डुहां दः हुडाम् इत्येव मनसि स्थापितं वसुस्रंसु ध्वंस्वन डुहां दः तिप्यनस्तेः सिपि धातोरुर्वा दश्च इर्वोरुपधाया दीर्घ इकः हलि च उपधायाञ्च नभकुर्छुराम् अदसो सेर्दादु दोमः एत ईद् बहुवचने वाक्यस्य टेः प्लुत उदात्तः प्रत्यभिवादे शूद्रे दूराधूते च हैहे प्रयोगे अस्तु महोदय धन्यवादः Patambya Mahodaya. Hand raising is not there in my system. Sorry for that. अस्तु Namaste Mahodaya. नमस्कारः हैहे प्रयोगे हैहे प्रयोगे हैहयोः गुरोरनृतो नन्यस्याप्येकैकस्य प्राचां होमभ्यादाने ये यज्ञकर्मणि प्रणवष्टेः याज्यान्तः अग्रे महोदय स्क्रीन ब्रूहि प्रेष्य स्रौषड्वौषोडा वाहनामादेः अग्नित् प्रेषणे परस्य च विभाषा पृष्ठप्रतिवचने हे महोदय प्रतिवचने प्रतिवचने हे धन्यवादः निगृह्यानुयोगे च आम्रेडितं भर्सने अङ्गयुक्तं तिङ् आकाङ्क्षं विचार्यमाणानां पूर्वं तु भाषायां प्रतिश्रवणे च अनुदात्तं प्रश्नान्ताभिपूजितयोः चिदिति चोपमार्थे प्रयुज्यमाने उपरि स्विदासीदिति च स्वरिताम्रेडिते वाणी कुमारी भगिनी you are not audible तौ एजौ प्रगुह्यस्य
प्रकृष्यादोराद्भूते पूर्वस्यार्थस्यादुत्तरस्ये द्युतौ तावदेव भगिनि, इतोपि स्क्राल् न भवति। धन्यवादः महोदय। नैव अन्तिमं सूत्रमस्ति। तयोर्व्यावचि संहितायाम् Am I audible properly? Can someone confirm? महोदय न श्रूयते। You are Vani audible, Kumari but Bhagini. she was not. Vani Kumari Bhagini. महोदय Last sutra. तयोर्व्यावचि. एकनिमिषम्। तयोर्यावचि संहितायां पूर्वत्र अचि षठोर नसस्त एत ईच् तिद् इत्यष्टौ इति पाणिनीयसूत्रपाठे इत्यष्टौ इति पाणिनीयसूत्रपाठे अष्टमाध्याये द्वितीयः पादः। धन्यवादः। धन्यवादः। सम्यक् उक्तं। सन्दालपद्मावती। अथ पाणिनीयसूत्रपाठे अष्टमाध्याये द्वितीयः पादः। पूर्वत्र सिद्धं न लोपसुप्स्वरसंज्ञा तु विधिषु कृति न मुने उदात्तस्वरितयोर्यणः स्वरितोऽनुदात्तस्य एकदेशा उदात्तेनोदात्तः स्वरितो क्षम्यता एकादेश उदात्तेनोदात्तः स्वरितो वानुदात्ते पदादौ न लोपः प्रातिपदिकान्तस्य न लोपः प्रातिपदिकान्तस्य न निसम्बुद्ध्योः मादुपदायाश्च मतोर्वायवादिभ्यः झयः संज्ञायाम् आसन्दिवदष्टिवत् चक्रीवत् कक्षीवत् द्रुमण्वत् चर्मण्वति उदन्वान् उददौ च राजन्वान् सौराज्ये छन्दस्सिरः आनोनुट् नाद्घस्य कृपोरोलः उपसर्गस्य यतो सुपसर्गस्यायतो ग्रोयनि अचि विभाषा परेश्च संयोग क्षम्यतां न जाने चिन्ता नास्ति। संयोगान्तस्य लोपः धन्यवादः। सम्यक्। नेक्स्ट हेमावती शंकर भगिनी, you are on mute. Sorry. प्रथमतः आरम्भं करोमि। अचि विभाषा परेश्च घाङ्कयोः संयोगान्तस्य लोपः रात्सस्य धिच झलो झलि ह्रस्वादङ्गात् इट ईटि स्खो संयोगाद्योरन्ते च चोः कुः। स्क्रोल् करोति वा महोदय? चोः कुः होढः दादेर्धातोर्घः वादृह मुहष्णुहष्णि हां नहोधः आहस्थः व्रश्च व्रश्च सृज मृज यज राज ब्राज छशां शः एकाचो बशो भष झषन्तस्य ध्वोः ददतस्तोश्च ददस्तथोश्च झलाञ्जशोन्ते जशस्तोर्धोदः षडौकसी रदाभ्यां निष्ठान्। धन्यवादः। धन्यवादः। नेक्स्ट भरणीश्वरी भगिनी। नमस्ते महोदय। नमस्कारः। षडोह
रथाभ्यां निष्ठादो नः पूर्वस्य च दः संयोगातेरादो धातोर्यन्वतः ल्वादिभ्यः ओदीदक्ष शिक्ष्यो दीर्घात् अक्ष्योस्पर्श अंजोनपाधाने दिवो विजगीषायां विभो निर्वाणो विजिगीषायां दिवो विजिगीषायां निर्वाणो वादे शुपः कः पचो वः क्षयो मः प्रत्यसोऽन्यतरस्याम् अनुपसर्गात् पुल्लक्षिब् कृशोल्लाघाः नुदविधोऽन्तत्राग्राह्रिभ्योऽन्यतरस्यां न द्वाख्या प्रमूर्च्छित नध्याख्या प्रच्य नध्याख्या विमुच्यमदाम् द्यक्या प्रमूर्च्छिमधां वित्तो भोः प्रत्ययोः वित्तं शकलं प्रत्यययोः वित्तो भोः प्रत्यययोः वित्तं शकलं मरण्ये नसत् ऋणमाधमर्ण्ये ऋणमाधमरण्ये नसत् मर्ण्ये मरण्ये इति नास्ति मर्ण्ये म इर् इन् ए मर्ण्ये मरण्ये पुनः ऋण नसत् निष्तत् just can you repeat that ऋणमाधमरण्ये so you are telling ऋणमाधमरण्ये maranye इर् it is not maranye it is maranye ऋणमाधमरण्ये इर् मन्ये मरण इति नास्ति there is no marण्ये marण्ये after in ir should become before n yes ma mar marne ye marne ऋणमाधमरण्ये right पुनः ऋणमाधमरण्ये maranye maranye so you are telling maranye ma ir in a means that refa is after before in correct after m nama I am saying the repa correct ऋणमाधमरण्ये but you are telling repa along with akara it is just repa see what you are telling is maranye ऋणमाधमरण्ये yes it is actually ऋणमाधमन्ये maranye ऋणमाधमरण्ये I am unable to communicate how to tell ऋणमाधमरण्ये it is not maran iti nasti marn see what you are wait I will just Mar. First you can speak mar, then ye mar, not mara. Mar. correct Maranye. so just a second Kshamyatam Bhagini, marnye. It is very simple. Maranye. Maranye. just a second Bhagini. I request everyone to just let me explain. So this is one and this is another. Is the screen visible, Bhagini? Yes, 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 Mahoday. So
How will you spell this? This is Maranye. Now what is this? Maranye. Ir in a. See, you are telling ir, but while you are telling, that is while you are joining, you are telling maranye. Okay. Ra is coming. It is not ra. R. Marn. Maranye. Maranye. Still, I don't know if I am. Okay. Like varna, varanye, like varna, marana, maranye. Okay, Bharaneshwari, just practice once. Maybe I am able to communicate properly. But just listen to the recording. Just you record this sutra once. You listen what you are telling and what is the actual pronunciation here. So you will get to know the difference. But anyhow, you are telling correctly. That is, you know the concept well. Just in pronunciation, just you need to correct. Not means it is not clear. It is not clear for me. Maybe you are telling properly, but for me, it is not clear. So don't worry about it. Okay, with practice, you will get. Not a problem. Dhanyawad. Have a good Samay. Dhanyawad. Thank you. Okay. Next. Subbaram. Mahodaya, namaskara, Mahodaya. Namaskara. From 63, 53, 56. 61. 61. You have to scroll down, sir. 61, where it is? 61, okay. 61. Nasatta nishatta protarta sorta gortani chandasi. Quin prichayasya kuhu na sherva mono dhato. Screen you have to up. Mono dhato moscha sa sajashoruhu avaya svetava purodascha ahan prosupi amnarodha ravirityu bhayatachandasi bhuvassa mahavyahrutehu vasumsram sudvamsvana duham daha tipyanasteh sipidatorurva dascha rupadhayat dirghayikaha alicha upadhayam cha na bhukurchuram adaso ser dadudo maha eta yit bahuvachane. Samay. Dhanyawad. Namaskara, Mahodaya. Dhanyawad. Namaskara. Anuradha Vandi. Namaskara, Acharya. Namaskara. From 81, I have to chant. 81. 81. एत ईत बहुवचने वाक्यस्य टेः प्लुतौ उदात्तः प्रत्यभिवादे शूद्रे दूराद्भूते च हैहे प्रयोगे हैहयोः गुरोर्नृतोऽन्यत अन्त्यस्यापेकस्य प्राचाम् ओमभ्यादाने ये यज्ञकर्मणि प्रणवष्टेः याजान्तः ब्रूहि प्रेषषौषड् वौषड् वहाना मादेः अग्निप्रेषणे ब्रूहि प्रेषषौषड् वौषडा वहाना मादेः अग्निप्रेषणे परस्य च विभाषा पृष्ठ प्रतिवचने हे निगृह्यानुयोगे च आम्रेडितं भर्त्सने अंगयुक्तं तिंगाकांक्षं विचार्यमाणानां पूर्वं तु भाषायां प्रतिश्रवणे च
अनुदात्तं प्रश्नान्ताभिपूजितयोः चिदिति चोपमार्थे प्रयुज्यमाने उपरि स्वीदासीदिति दासीदिति च म्रेडिते सूया सम्मति कोपकुत्सनेषु क्षियाशि प्रैपेषु तिङ्गाङ्काङ्क्षम् अनन्त्यस्यापि प्रश्नाख्यानयोः प्लुतावैच ईदूतौ एचो प्रगृह्यस्यादूराद्धूते पूर्वस्यार्धस्यात् उत्तरस्येदुतौ तयोर्यावचि संहितायाम् पूर्वत्रा अचि षडोर्न सत्त एत ईच चिद् इत्यष्टौ इति पाणिनीय सूत्रपाठे अष्टमाध्याये द्वितीयः पादः। धन्यवादाः. धन्यवादाः. Anyone else would like to tell? Kindly raise your hand. Sonia Bhagini, would you like to tell? Yeah. Okay. इति पाणिनीय सूत्रपाठे अष्टमाध्याये द्वितीयः पादः. पूर्वत्र सिद्धं न लोपस्सु स्वरसंज्ञातुग्विदिषु कृति न मुने उदात स्वरितयोर्यनस्वरितोऽनुदात्तस्य एकादेश उदात्तेनोदातः स्वरितो वानुदात्ते पदादौ न लोपः प्रातिपदिकान्तस्य नङि सम्बुद्ध्योः मादुपधायश्च मतोर्वोयवादिभ्यः क्षयः संज्ञायाम् आसन्दीवत् अष्टीवत् चक्रीवत् कक्षीवत् रुमन्वत् चर्मन्वति. Just a second. So there, asandivadashtivat. So there, don't give a pause. That is pause in the sense. Asandivat ashtivat is not required. Asandivad ashtivat chakrivat. Asandivadashtivat. Okay. From there you have that jitsa. So Asandivadashtivat chakrivat kakshívat drummanvat charmanvati. Udanvanudathau cha rajanvan saurajye chandasiraha anonut nadkhasya kruporolaha upasargasya yatau groyani achibibhasha परिश्चखंयोः. धन्यवादः. धन्यवादः. सम्यक्. सुब्बालक्ष्मी भगिनी. नमस्कारः आचार्य. नमस्कारः. ग्रोयङि अचिविभाषा परेश्चघाङ्कयोः संयोगान्तस्य लोपः रात्सस्य धिच झलोझलि ह्रस्वादङ्गात् इट ईटि स्कोः संयोगाद्योरन्ते च चोः कुः होढः दाधेर्धातोर्घः वादृहमुहश्नुहश्निहाम् नहोधः आहस्तः व्रश्च भ्रश्च सृज मृज यज राज भ्राज छशांशः एकाचोबशोभश झषन्तस्य स्त्वोः दधस्तथोश्च झलाञ्जशोन्ते जशस्तथोर्धोधः षडोः कस्सि रथाभ्याम्. धन्यवादः आचार्य. लंका सूर्य. महोदय षडोकसि रथाभ्यां निष्ठतो न पूर्वस्य च दः संयोगात् रथाभ्यां निष्ठतो न पूर्वस्य च दः
संयोगादेरातो धातोर्यण्वतः विवादिभ्यः ओदितश्च क्षियो दीर्घात् श्रियोस्पर्शे अंशोनपादाने दिवो विजिगीषायां निर्वाणो वाते सुषक्कः पचो वः क्षयो महा क्षायो महा प्रस्थ्योऽन्यतरस्याम् अनुपसर्गात् पुल्लक्षीवकृशोल्लाघाः नुदविदोऽन्तत्राघ्राहरिभ्योऽन्यतरस्याम् नाध्याख्याप्रूमोचितमदम् वित्तो भोगप्रत्यययोः भित्तं शकलं मोनो धातोः ऋणमाधमर्ण्ये न सप्तनिषत्तानुक्तप्रतूत्तसोत्तगोत्तानि छन्दसि क्विन् प्रत्ययस्य धन्यवादः. Next, who would like to chant? Kindly raise your hand. Raghavendra Mahodaya. Namaste Mahodaya. Namaskar. From 61, right? Nasatta nishattanutta praturta surta gurtani chandasi quin pratyayasya kuhu nasherva mono dhatoh moshcha sasujuhoruhu avaya shvetavah purodascha ahan rosupi आम्नरूधरवरित्युभयता छन्दसि भुवश्च महाव्याहृतेः वसुस्रं सुध्वं स्वनडुहां दः तिप्यनस्ते सिपि धातोरुर्वा दश्च रोरुपधाया दीर्घ इकः हलि च उपधायाञ्च न भकुर्छुराम् अदसोऽसेर्दादु दोमः एत बहुवचने वाक्यस्य टेः प्लुत उदात्तः. अलम शारदा भाई. प्रत्यभिवादे शूद्रे दूराद्धूरे च हैहे प्रयोगे हैहयोः गुरोरनृधो नन्द्यस्याप्येकैकस्य प्राचाम् ओमभ्यादाने ये यज्ञकर्मणि प्रणवष्टेः याज्यान्तः ब्रूहि प्रेष्य स्रौषड्वौषधावहनामादेः अग्रीत् प्रेषणे परस्य च विभाषा पृष्ठप्रतिवचने हेः निगृह्यानुयोगे च आम्रेडिदं वर्त्सने अङ्गयुक्तं तिङ् आकाङ्क्षं विचार्यमाणानां पूर्वं तु भाषायां प्रतिश्रवणे च अनुदात्तं प्रश्रान्ताभिपूजितयोः चिदिति चोपमार्धे प्रयुज्यमाने उपरि स्विदासीदीति च स्वरितमाम्रेडिदे सूया सम्मदिको कोभ कुत्सनेषु श्रिया शीप्रैषेषु तिङ् आकाङ्क्षम् अनन्त्यस्यापि प्रश्नाख्यानयोः प्लुदावैश्च इदुतौ एजो प्रगृह्य स्यादूरादूदे पूर्वस्यार्धस्यादुत्तरस्येदुतौ तयोर्व्यावचि संहितायां पूर्वत्र अचि षठोर्नसत्त एदयीच् छित् इत्यष्टौ इति पाणिनीयसूत्रपाठे अष्टमाध्याये द्वितीयः पादः. धन्यवादः महोदय. May I ask a question? Hi.
Yes, Bhai. With nasatta etaichi, we have to pronounce the sandhi there, nasattai tait or no? We can pronounce nasattaita each, but Okay. between eta each you don't combine. No. Okay. Okay. Purvatrachi shador nasattaita each. Okay. Thank you. अथ पाणिनीयसूत्रपाठे अष्टमाध्याये तृतीयः पादः अथ पाणिनीयसूत्रपाठे अष्टमाध्याये तृतीयः पादः अथ पाणिनीयसूत्रपाठे अष्टमाध्याये तृतीयः पादः मतुवसोरुसम्बुद्धौ छन्दसि मतुवसोरुसम्बुद्धौ छन्दसि मतुवसोरुसम्बुद्धौ छन्दसि अत्रानुनासिकः पूर्वस्य तु वा अत्रानुनासिकः पूर्वस्य तु वा अत्रानुनासिकः पूर्वस्य तु वा आतोटि नित्यम् आतोटि नित्यम् अनुनासिकात् परोनुस्वारः अनुनासिकात् परोनुस्वारः अनुनासिकात् परोनुस्वारः समस्सुटि समस्सुटि पुमः खय्यं परे पुमः खय्यं परे नश्चव्यप्रशान् नश्चव्यप्रशान् उभयथर्क्षु उभयथर्क्षु दीर्घादटि समानपादे दीर्घादटि समानपादे नृन्पे नृन्पे स्वतवान् पायौ स्वतवान् पायौ कानां रेडिते कानां रेडिते दोढे लोपः ढोढे लोपः रोरि खरवसानयोर्विसर्जनीयः खरवसानयोर्विसर्जनीयः रोस्सुपि भो भगो घो पूर्वस्य योषि भो भगो अपूर्वस्य योषि योर्लघुप्रयत्नतरः शाकटायनस्य व्योर्लघुप्रयत्नतरशाकटायनस्य लोपशाकल्यस्य लोपशाकल्यस्य ओतोगार्ग्यस्य ओतोगार्ग्यस्य नीचपदे उञ्च पदे हलि सर्वेषां मोनुस्वारः मोनुस्वारः नश्चापदान्तस्य झलि नश्चापदान्तस्य झलि मोराजिसमक्वौ मोराजिसमह्वौ हेमपरे वा न परेणः नोः कुक्तुक्षरि कुक्तुक्षरि ढस्सि धुट् डस्सि धुट् नश्च शितुक् नमो ह्रस्वादचि गमुन्नित्यम् नमो ह्रस्वादचि ङमुन्नित्यम् मय उयो वो वा विसर्जनीयस्य सः शर्परे विसर्जनीयः
शर्परे विसर्जनीयः शर्परे विसर्जनीयः वाशरि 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 कुप्वोः कप् कह्वौ च कुह् कुप्वोः कह्वौ च वोः कः पौच कुप्वोः कः पौच सोपदादौ सोपदादौ इणशः इणश्यः इणश्यः नमस्पुरसोर्गत्योः नमस्पुरसोर्गत्योः इदुदुपधस्य च प्रत्ययस्य इदुदुपधस्य च प्रत्ययस्य तिरसोऽन्यतरस्याम् तिरसोऽन्यतरस्यां द्विस्त्रिश्चतुरिति कृत्वोऽर्थे द्विस्त्रिश्चतुरिति कृत्वोऽर्थे सुसोः सामर्थ्ये ईसुसोः सामर्थ्ये नित्यं समासेनुत्तरपदस्थस्य नित्यं समासेनुत्तरपदस्थस्य अतः कृकमिकं सकुम्भपात्रकुशाकर्णीष्वनव्ययस्य अतः कृकमिकं सकुम्भपात्रकुशाकर्णीष्वनव्ययस्य अतः कृकमिकं सकुम्भपात्रकुशाकर्णीष्वनव्ययस्य अधः शिरसि पदे अधः शिरसि पदे कस्कादिषु च कस्कादिषु च छन्दसि वा प्राम्रेडितयोः छन्दसि वा प्राम्रेडितयोः कः करत् करति कृधि कृतेष्वनदितेः कः करति कृधि कृतेष्वनदितेः कः करति कृधि कृतेष्वनदितेः पञ्चम्याः परावध्यर्थे पञ्चम्याः परावध्यर्थे पातौ च बहुलम् आतौ च बहुलम् षष्ट्याः पतिपुत्रपृष्ठपारपदपयस्पोषेषु षष्ठ्याः पतिपुत्रपृष्ठपारपदपयस्पोषेषु षष्ठ्याः पतिपुत्रपृष्ठपारपदपयस्पोषेषु इडाया वा इडाया वा अपदान्तस्य मूर्धन्यः अपदान्तस्य मूर्धन्यः सहेस्साडः सहेस्साडः इण्कोः इण्कोः नुं विसर्जनीयशर्व्यवायेऽपि नुं विसर्जनीयशर्व्यवायेऽपि आदेशप्रत्यययोः शासिवसि घसीनां च शासिवसि घसीनां च सौतिण्योरेव षण्यभ्यासात् स्तौतिण्योरेव षण्यभ्यासात् सस्विदिस्वदिसहीनां च सस्विदिस्वदिसहीनां च प्राक्सितादड्व्यवायेऽपि स्थादिष्वभ्यासेन चाभ्यासस्य उपसर्गात् सुनोति सुवति स्यति स्तौति स्तोभति स्थास्येन यः सेधसि च संजस्वञ्जाम् उपसर्गात् सुनोति सुवति स्यति स्तौति स्तोभति स्थासेन यः सेधसि च संजस्वञ्जाम् उपसर्गात् सुनोति सुवति स्यति स्तौति
स्तोभसितस्थासेनय सेधसि च सञ्जस्वञ्जाम् सदिरप्रतेः सदिरप्रतेः स्तम्भेः स्तन्धेः अवाच्चालम्बनाविदूर्ययोः अवाच्चालम्बनाविदूर्ययोः वेश्चस्वनो भोजने वेश्चस्वनो भोजने परिनिविभ्य सेवसितसय सिवुसः सुट्स्तुस्वञ्जाम् परिनिविभ्यसेवसितसयसिवुसः सुट्स्तुस्वञ्जाम् परिनिविभ्यसेवसितसयसिवुसः सुट्स्तुस्वञ्जाम् शिवादीनां वाड्वय अड्व्यवायेऽपि शिवादीनां वाड्व्यवायेऽपि अनुविपर्यभिनिभ्यस्यन्दतेरप्राणिषु अनुविपर्यभिनिभ्यस्यन्दतेरप्राणिषु वे स्कन्देरनिष्ठायाम् वेस्कन्देरनिष्ठायाम् परेश्च परिस्कन्दः प्राच्य भरतेषु स्फुरति स्फुलत्योर्निर्निविभ्यः स्फुरति स्फुलत्योर्निर्निविभ्यः वे स्कभ्नातेर्नित्यम् वेस्कभ्नातेर्नित्यम् इणशीध्वंलुङ्लिटाङ् धोङ्गात् इणशीध्वं लुङ्लिटान् धोङ्गात् विभाषेटः विभाषेटः समासेऽङ्गुले सङ्गः समासेऽङ्गुले सङ्गः भीरोस्थानम् भीरोस्थानम् अग्नेस्तुत्स्तोमसोमाः अग्नेस्तुत्स्तोमसोमाः ज्योतिरायुषस्तोमः ज्योतिरायुषस्तोमः मातृपितृभ्यां स्वसा मातृपितृभ्यां स्वसा मातुः पितुर्भ्यामन्यतरस्याम् पितुर्भ्यामन्यतरस्याम् अभिनिसस्तनः शब्दसंज्ञायाम् अभिनिसस्तनः उपसर्गप्रादुर्भ्यामस्तिर्यच्परः उपसर्गप्रादुर्भ्यामस्तिर्यच्परः सुविनिर्दुर्भ्यः सुपिसूति समाः सुविनिर्दुर्भ्यः समाः निनदीभ्यां स्नातेः कौशले निनदीभ्यां स्नातेः कौशले तत्र विसर्गः नास्ति सूत्रं प्रतिष्णातम् कपिष्ठलो गोत्रे पृष्ठोग्रगामिनी वृक्षासनयोर्विष्टरः छन्दोनाम्नि च गवियुधिभ्यां स्थिरः विकुशमि परिभ्यस्थलम् अम्बाम्बगो भूमि
एकनिमिषम् अम्बाम्बसूत्रम् अम्बाम्बगो भूमि सव्याप अम्बाम्बगो भूमि सव्याप अम्बाम्बगो भूमि सव्याप द्वित्रिकुशे कुशङ्क्वङ्गु द्वित्रिकुशे कुशङ्क्वङ्गु द्वित्रिकुशे कुशङ्क्वङ्गु मञ्जि पुञ्जि परमे बर्हिर्दिव्यग्निभ्यस्तः मञ्जि पुञ्जि परमे बर्हिर्दिव्यग्निभ्यस्तः मञ्जि पुञ्जि परमे बर्हिर्दिव्यग्निभ्यस्तः अम्बाम्बगो भूमि सव्याप द्वित्रिकुशे कुशङ्कुस् अम्बाम्बगो भूमि सव्याप द्वित्रिकुशेकु शङ्क्वङ्गु मञ्जि पुञ्जि परमे बर्हिर्दिव्यग्निभ्यस्तः अम्बाम्बगो भूमि सव्यापि द्वित्रिकुशे कुशङ्क्वङ्गु मञ्जि पुञ्जि परमे बर्हिर्दिव्यग्निभ्यस्तः अम्बाम्बगो भूमि सव्याप द्वित्रिकुशे कुशङ्क्वङ्गु मञ्जि पुञ्जि परमे बर्हिर्दिव्यग्निभ्यस्तः उत्तमं सुषमादिषु च सुषामादिषु च एति संज्ञायामगात् एति संज्ञायामगात् ये दीर्घः अस्ति अतः येति संज्ञायामगात् एति संज्ञायामगात् नक्षत्राद्वा नक्षत्राद्वा ह्रस्वात्तादौ तद्धिते ह्रस्वात्तादौ तद्धिते निसस्तपतौ वनासेवने निसस्तपता वनासेवने निसस्तपता वनासेवने युष्मत्तत्तक्षुः सारी युष्मत्तत्तक्षुषु युष्मत्तत्तक्षुः श्वन्तः पादम् युष्मत्तत्तक्षुष्वन्तः पादम् युष्मत्तत्तक्षुष्वन्तः पादम् यजुष्ये केषाम् ऋतस्तोमयोश्छन्दसि तदेव खलु किम्ब हरि ओम् स्तुतस्तोमयोश्छन्दसि तदेव खलु स्तुतस्तोमयोश्छन्दसि पूर्वपदात् सुञः सनोतेरनः सहेः पृतनर्ताभ्यां च न रपरसृपि सृजि स्पृशि स्पृहि सवनादीनाम् नरपरसृपि सृजि स्पृशि स्पृहि सवनादीनाम् सात्पदाद्योः सिचो यङि सेधतेर्गतौ प्रतिस्तब्धनिस्तब्धौ च प्रतिस्तब्धनिस्तब्धौ च सोढः स्तम्भुसिवुसहाञ्चङि सुनोतेस्य सनोः तदेव परस्य लिटि दिव्यबिभ्योद्वयवायेवाच्छन्दसि
निव्यभिभ्योर्द्व्यवाये वा छन्दसि निव्यभिभ्योर्द्व्यवाये वा छन्दसि मतुवसोरु ऊच इदुपधस्य स्तौतिन्योर्भीरोर्हस्वात्तादौ एकोनविंशतिः मतुवसोरुच इदुपधस्य स्तौतिन्योर्भीरोर्हस्वात्तादावेकोनविंशतिः मतुवसोरुच इदुपधस्य स्तौतिन्योर्भीरोर्हस्वात्तादावेकोनविंशतिः स्तौतिन्योर्भीरोर्हस्वात्तात् पुनः वदतु मतुवसोरुच इदुपधस्य स्तौतिन्योर्भीरोर्हस्वात्तादावेकोनविंशतिः इति पाणिनीयसूत्रपाठे अष्टमाध्याये तृतीयः पादः इति पाणिनीयसूत्रपाठे अष्टमाध्याये तृतीयः पादः इति पाणिनीयसूत्रपाठे अष्टमाध्याये तृतीयः पादः उत्तम अनुच्चारणं विहान महोदयेन कृतं स्नेहा भगिनी अपि अग्रिमकक्षातः आगच्छामि इति उक्तवती सा अद्य अस्ति वा न वा इति जाने आम् अस्मि महोदय नमस्कारः राम राम कथमस्ति भवती सम्यक् अस्ति वा आं सम्यक् अस्मि महोदय अग्रिमकक्षातः अवश्यं भवत्या वक्तव्यम् अस्तु अवश्यं महान् सन्तोषः अस्तु अग्रिमकक्षातः इदानीम् इतोपि एककक्षा वर्तते इति चिन्तयामि अष्टमाध्यायस्य तृतीयपादस्य तदेककक्षां कुर्मः अनन्तरं 8-4 we will start 8-4 अपि एवं कुर्मः 8-3 we will practice कुर्मः लोकाः समस्ताः सुखिनो भवन्तु स्नेहा भवती कैमरा ऑन कृत्वा भवत्याः दर्शनम् एकवारं कारयतु भवत्याः धन्यवादः महोदय स्नेहा भगिनी भवत्याः दर्शनेनैव अहम् आनन्दम् अनुभवामि एकवारं दर्शनम् अवश्यं सर्वेषां समीपे अहम् एकमेव वदामि कृपया वीडियो ऑन कुर्वन्तु भवत् दर्शनं कारयन्तु दर्शनेन अहम् आनन्दम् अनुभवामि एकवारं पश्यामि चेत् अहं मम ऊर्जा इतोपि वर्धिता भवति my energy increases only when I see all of you so sometime in between you can show your face so that धन्यवादः महोदय Arun Kumar Tangavel today he is very silent so okay all of you please show your face tena aham anandam anubhavami astu excellent so from next class Sneha will come Sneha will also recite ram ram Sri Vidya katham asti bhavati How are you is asking. I feel fine. Excellent. We are very happy to see you every day in the class. Whenever I see you in class, I am very happy. Dhanyavadaha. Thank you. Ram Ram. Ram Ram Ram. Ram Ram. You will be the youngest person to memorize Ashtadhyayi. By Bhagavan's grace. Bhagavan's grace, correct. Purely by Bhagavan's grace, you will be the youngest person to memorize Ashtadhyayi. Okay, by Guru's grace. Guru's grace. Okay, धन्यवाद. Okay. She is going to Sringeri, Mahodaya, for Guru Samarpana. This one, this Sunday. I am also there. At that Oh, Ram Ram. for the same program, I am there. Okay.